अस्तु यथा क्रमं प्रार्थनाश्लोकैः आरभामहे। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः गुरु साक्षात् साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। अस्तु सर्वेषां अस्मिन् वर्गे स्वागतम्। I have sent it. अस्तु उत्तमं। Just tell me how clear it is. I mean, whether you are able to read it. स्पष्टमेव भवति। I've sent one question, one this thing. उत्तमं। Should I send the second one also? यदि शक्यते कृपया। I'll do it. अस्तु वयं अद्य किञ्चित् प्रश्नपत्राणि परीक्षायाः प्रश्नपत्राणि किञ्चित् परिशीलयामः। कथं प्रश्नाः भविष्यन्ति, किम् अस्माभिः ज्ञातव्यम्, इतोपि ज्ञातव्यम् इति वयं पश्यामः। अस्तु अहं मम क्षम्यतां मम दृश्यस्य संविभाजनं करोमि एकनिमिषम्। अस्तु भवन्तः द्रष्टुं शक्नुवन्ति इति मन्ये। अत्र बालस्थाने अपि कानिचन प्रश्नपत्राणि सन्ति। तेषु एतद् अन्यतमम् अस्ति। अहम् एकनिमिषम् उद्घाटयामि एतत्। एकनिमिषम्। प्रेषितवती। अस्तु उत्तमं, धन्यवादः। प्रथमप्रश्नपत्रस्य उत्तराणि अपि सन्ति, तदपि प्रेषितवती। ओ उत्तमम्, अस्तु। द्वितीयस्य उत्तराणि न दत्तं, परन्तु प्रथमस्य उत्तराणि दत्तं। अस्तु अत्र एतत् प्रश्नपत्रं प्रथमं वयं परिशीलयामः। अत्र गतवर्षस्य अथवा 20उत्तर-2000 वर्षस्य प्रश्नपत्रम् अस्ति एतत्। अत्र पश्यामः चेत् वयं तु लौकिकन्यायान्, सुभाषितानि, प्रहेलिकाः एतत् सर्वं पठितवन्तः। अस्तु इतोपि प्रायः सुभाषितानि सन्ति अवशिष्टानि, यानि अस्माभिः न एतावत्पर्यन्तं न पठितानि, परन्तु पठिष्यामः। अत्र तानि एव पृष्ठानि सन्ति। पश्यन्तु, सूक्तयः सन्ति। प्रत्येकम् अध्यायस्य आरम्भे एका सूक्तिः अस्ति, दत्ता अस्ति। ताः अपि वयं पठेम। एतद्
एतत् पर्यन्तं न पठितवन्तः परन्तु पठेम परीक्षार्थं पठेम अत्र सूक्त्योः अभिप्रायं अस्तु अत्र कन्नडभाषया परन्तु अस्माकं कृते आङ्ग्लभाषया लिखत इति अत्र एवं सूक्तयः सन्ति प्रथम पाठे अस्ति प्रथमं प्रश्नं प्रथमपाठे अस्ति सतामि सन्देहपदेषु वस्तुषु प्रमाणमन्तः करणप्रवृत्तयः अन्तःकरणप्रवृत्तयः प्रमाणम् अन्तःकरणप्रवृत्तयः अस्तु एतद् प्रायः अस्माभिः न पठितं परन्तु चिन्तां मा कुर्वन्तु पठिष्यामः अस्तु एतद् पठितव्यं भवति अनन्तरं प्रहेलिकाः सन्ति अत्र पश्यन्तु वाक्यद्वयं वा वाक्यत्रयं वा उपयुज्य एतस्य एतस्य तात्पर्यं लिखन्तु तावदेव यत् पुस्तके दत्तं तदेव लिखामः चेत् वरं तदेव पर्याप्तम् अनन्तरं प्रहेलिकानाम् अर्थम् उत्तरं च लिखत इति अत्र अस्तु अर्थम् उत्तरं च अतः पर्वताग्रे रथो याति भूमौ तिष्ठति सारथिः चलति वायुवेगेन पदमेकं न गच्छति एतद् सम्यक् सम्यक् कुम्भकारस्य चक्रम् इति जानीमः तद् कथं किमर्थम् इति आङ्ग्लभाषया एव लेखितुं शक्नुमः यदि संस्कृतभाषया लेखितुम् इच्छन्ति तदपि कुर्वन्तु परन्तु शिक्षापरीक्षायाम् एकं मनसि स्थापयन्तु यत् बहु अस्ति लेखनाय बहु अस्ति प्रश्नपत्रं तु दीर्घम् अस्तु उत्तरपत्रं तु दीर्घं भविष्यति यदि वयं सर्वं संस्कृते लिखामः किञ्चिदेव लिखामः चेत् पर्याप्तं परन्तु बृहत् विवरणं दद्मः चेत् समयः न भविष्यति यतः बहु अस्ति लेखितुं बहु अस्ति अतः झटिति एतत् सर्वं कुर्वन्तु यावत् झटिति कर्तुं शक्नुवन्ति तावत् वरम् अतः अत्र यत् अस्माकं पुस्तके अपि यत् दत्तमस्ति तदेव पर्याप्तम् अत्रापि पूर्वोऽयं मया दृष्टः एवम् एतद् वयं पूर्वमेव अस्तु दृष्टवन्तः अशोकः इति अस्तु अनन्तरं सुभाषितानि सन्ति सुभाषितानां कृते अत्र एव ते वदन्ति किं किं करणीयम् इति अन्वयार्थं विलिख्य तात्पर्यं लिखन्तु अस्तु अत्र पुनः अस्माकं अस्तु अत्र अन्वयार्थम् इत्युक्ते अन्वयरचनां मा कुर्वन्तु अत्र अन्वयक्रमेण लिखन्तु तावदेव इदानीं कथम् एतद् वदामः शास्त्राणि अधीत्यापि भवन्ति मूर्खाः यः तु क्रियावान् पुरुषः सः विद्वान् इत्युक्ते अन्वयरचनं अन्वयरचनां अत्र न कुर्मः अन्वयार्थं विलिख्य अन्वयरचना I mean, what is the difference? Anvayartham, again we have to write the words in the order. Change the order? I mean, put the order in prose order? Change the order, put it in prose order, tavadeva. Anvaya Rachana. That is Anvaya Rachana. That is Anvaya Rachana.
अस्तु अस्तु सम्यक् परन्तु same thing, no? Anvayar. तत्र अन्वयरचनायाः समये वयं किं तत्र आकाङ्क्षपद्धतिम् अनुसृत्य प्रश्नान् पृष्ट्वा प्रत्येकं प्रश्नस्य उत्तरं दत्वा तथा दीर्घं वाक्यं कुर्मः परन्तु अत्र तत्सर्वं न अपेक्षितं केवलं प्रोस् आर्डर् तत्र वाक्यानि लिखन्तु तावदेव पर्याप्तम् अन्वयार्थं विलिख्य तात्पर्यम् आङ्ग्लभाषया लेखितुं शक्नुमः तावत् पर्याप्तम् अत्र आकाङ्क्षा तत्सर्वम् अत्र न अपेक्ष्यते मनसि कृत्वा पदविभागः तत्सर्वमपि न अपेक्ष्यते आम् तत् अस्तु तत् कृत्वा एव वयं प्रोस् आर्डर् मध्ये लिखामः अस्तु तथा कुर्मः षड् अङ्कानि अस्ति वा आम् आम् द्वयोः सुभाषितयोः 3 marks for each. 3 marks for each. सत्यम् अतः सूक्तयः सूक्तिः जानन्तु प्रहेलिकाः जानन्तु सुभाषितानि जानन्तु एतद् अस्तु अनन्तरं श्लोकयोः पदविभागम् अन्वयरचनां च कृत्वा तात्पर्यं लिखन्तु अत्र अस्तु भगवद्गीतायाः श्लोकाः सन्ति पश्येतान् पाण्डुपुत्राणाम् आचार्य महतीं समम् अत्र अस्तु पुनः बहु किमपि न लिखामः अत्र यत् पृष्टं तदेव कुर्मः अत्र पदविभागः पदविभागं ते वदन्ति अतः पदविभागं कृत्वा अन्वयरचनां कुर्मः अत्र अन्वयरचनायाः समये किं कुर्मः इत्युक्ते तत्र प्रश्नान् पृच्छामः आकाङ्क्षापद्धतिः अस्ति किल अत्र प्रथमं क्रियापदानि जानीमः पश्य इति क्रियापदं किं पश्य चमुं पश्य कीदृशीं चमुं पश्य महतीं चमुं पश्य कः महतीं चमुं पश्य आचार्य त्वं महतीं चमुं पश्य तथा सम्पूर्णतया वयं तु न लिखामः परन्तु पश्य तदनन्तरं किं पश्य इत्युक्ते चमुं तथा एव लिखामः चेत् पर्याप्तं पुनः पुनः सम्पूर्णं वाक्यं लिखामः चेत् समयः न भविष्यति अतः एकं प्रश्नमेकम् उत्तरमेकम् एव लिखामः तत् पर्याप्तम् अन्ते तु अन्वयरचनां कुर्मः तथा पुस्तके तथा एव अस्ति पुस्तके अपि तथा एव अस्ति सम्यक् आम् अस्तु अन्वयं लिखित्वा अनन्तरं तात्पर्यम् आङ्ग्लभाषया लेखितुं शक्नुमः अस्तु अतः अत्र तु प्रत्येकं पदस्य पदपरिचयः अथवा किं पद प्रतिपदार्थः तत्सर्वम् अत्र विश्लेषणं मास्तु यतः अत्र पदविभागम् अन्वयरचना विभागः अन्वयरचना एव उच्यते तदेव कुर्मः चेत् पर्याप्तम् अस्तु अत्र पुनः लौकिकन्यायस्य विवरणं पुनः आङ्ग्लभाषया लिखन्तु अत्र तु पुनः 6 अङ्काः सन्ति इत्युक्ते प्रत्येकं लौकिकन्यायस्य 3 अङ्काः सन्ति अतः
वाक्यत्रयं वा लिखन्तु तदेव प्रत्येकम् अङ्कस्य एकं वाक्यं तदर्थम् एकं वाक्यं लिखन्तु तत् पर्याप्तम् अस्तु अत्र संस्कृतभाषया अत्रैव ते वदन्ति कस्यां भाषायां लिखामः इति अत्र संस्कृतभाषया पूर्णवाक्येन उत्तरं लिखतः सप्तानाम् इति अस्तु एतत् सर्वम् अस्माकं काव्यकथानां कथातः स्वीकृताः सन्ति प्रश्नाः पुनः अस्तु एतद् नारदः कस्य सन्देशं गृहीत्वा आगतवान् कोऽपि स्मरति वा इन्द्रदेवस्य इन्द्रदेवस्य सन्देशं गृहीत्वा आगतवान् तथा लिखामः परन्तु पूर्णवाक्येन इति ते वदन्ति अतः इन्द्रस्य इति लिखामः चेत् पूर्णं वाक्यं नास्ति अतः नारदः इन्द्रस्य सन्देशं गृहीत्वा आगतवान् तथा एव अस्तु एतत् सर्वं वयं लिखामः पुनः अस्तु अत्र अस्माकं प्रत्येकं अध्यायस्य अन्ते अत्र विषयाः तथा किमपि दत्तमस्ति विषयाः तथा किमपि अस्ति तत्र प्रत्येकम् अध्यायस्य संग्राह्यविषयाः सत्यं संग्राह्यविषयाः तत्र विवरणानि दत्तानि सन्ति तानि अपि वयं पठेम अस्तु सप्त चिरञ्जीविनः के They should be reproduced as it given. It is because it's given like a shlokam. I think we have to reproduce exactly. एवं वा अस्तु And I'm asking you. Because you know. तथा एव प्रतिपाठस्य अन्ते दत्तं अस्ति प्रति पाठम् अन्ते दत्तमस्ति सत्यम् अतः किञ्चित् पश्यन्तु अत्र सूक्तयः सूक्तिः वयं करिष्यामः अनन्तरं संग्राह्यविषयाः तु बहवः सन्ति प्रायः भवन्तः पठन्तु कक्षासु समयः अस्ति चेत् तत्रापि कुर्वन्तु अस्तु अत्र अनन्तरं पश्यन्तु ससन्दर्भं विवृणुत ससन्दर्भं विवरणं कुर्वन्तु इति अत्र कथा पुनः काव्य कथाद्वयम् अस्ति अस्माकं पुस्तके ताभ्यां प्रश्नाः स्वीकृताः भवन्ति प्रश्नाः इत्युक्ते वाक्यानि स्वीकृतानि प्रत्येकं वाक्यस्य अनोटेशन् कुर्मः व्याधिः वर्धमानः शत्रुः च नोपेक्षणीयौ इति अत्र बलरामः कृष्णं वदति like ERC explain with reference to context explain with reference like to that. context बाल्यवयसि पठितवन्तः बाल्ये ERC our time it was ERC I don't know सत्यम् एवम् अत्र ससन्दर्भं विवृणुत अत्र पश्यन्तु
कति अङ्काः सन्ति इति अत्र 12 अङ्काः सन्ति चतुर्णां कृते चतुर्णाम् अतः प्रायः प्रत्येकं चत्वारि उत्तरस्य चत्वारि त्रयः अङ्काः सन्ति अतः त्रीणि वाक्यानि पर्याप्तानि त्रीणि वाक्यानि कुत्र एतद् प्रवृत्तं कः कस्मै एतद् उक्तवान् अथवा उक्तवती तथा किञ्चित् विवरणं ददतु परन्तु बहु बृहत् इति न आवश्यकं यतः अत्र इतोपि बहु अस्ति प्रायः अतः प्रत्येकं प्रश्नस्य बहु समयः भविष्यति चेत् सम्पूर्णं पत्रं न समापयामः तदपि मनसि निदधतु अस्तु व्याधिः वर्धमानशत्रुः न उपेक्षणीयौ तथा अस्तु यथा शैलजा महोदया उक्तवती बलरामः श्री कृष्णम् एतत् वदति मन्त्रालोचनम् इत्यस्मिन् भागे तथा किमपि तत्पूर्वं किम् अभवत् तथा किञ्चित् विवरणं ददतु तावदेव अस्तु अत्र एतत् किम् एकं विषयम् अधिकृत्य 10 वाक्यैः संस्कृतेन लघुप्रबन्धं short essay. Sri Krishna Uddhava Mantralochana 10 sentences. बलरामाणां मन्त्रालोचनं 10 वाक्यैः See, if that is the case, previous questions also we have to write double the number of sentences or what? For 10 sentences, 5 marks. So that means for 3 marks, we have to write 6 sentences. No, but this is in Sanskrit, right? That's why. No, but Sanskrit, they should give harder, right? For 1 mark for 1 sentence. That's 10 right. marks, there, if you're writing in English, I think you should write an essay. You have to be. अस्तु भवतु लघुवाक्यैः लिखन्तु तावदेव लघुवाक्यैः बहु बृहन्ति वाक्यानि चिनुमः चेत् पुनः समयः तु न भविष्यति अतः लघुवाक्यानि लिखन्तु अर्जुनस्य तपसः परीक्षा कस्मात् ग्रन्थात् तथा लिखन्तु प्रथमं तथा किमपि 10 वाक्यैः लिखन्तु अस्तु एतदर्थं प्रायः कथाः सम्यक् जानन्तु तद् किं सुभाषितानि तथा सन्ति परन्तु प्रायः स्थूलतया वयं स्मरामः कथाः तु कथासु बहु वाक्यानि सन्ति बहु सन्दर्भाः सन्ति अतः कथाः प्रायः परीक्षायाः पूर्वम् एकवारं वा पठन्तु अतः सर्वं मनसि साक्षात् आगच्छति अस्तु अस्तु एतावत् पर्यन्तं सर्वं कण्ठस्थी करणाभ्यासः इति वदामि तत्सर्वं वयं किं मनसि स्थापयामः एव अन्यः मार्गः तु नास्ति परन्तु इतः परं
सर्वं तु व्याकरण अंशाः प्रायः एतत् सर्वं वयं एतेषां सर्वेषां प्रश्नानाम् उत्तरे कण्ठस्थीकरणस्य अवकाशः नास्ति अस्तु एतत् सर्वं वयं व्याकरणं पठित्वा एव जानीयामः अतः दत्तानां पदानां कृदन्तानाम् इतरवचने लिखत अत्र एकं वचनं दत्तमस्ति इतरवचने इत्युक्ते वचनद्वयम् इतरवचनद्वयं लिखत गच्छन्तम् एवं द्वितीया विभक्तिः गच्छन् गच्छन्तं गच्छन्तौ गच्छतः तथा वयं रूपाणि लिखामः एवम् अत्रापि अत्र अत्र का विभक्तिः गृह्णन्तु गृह्णतः गृह्णतोः गृह्णताम् सत्यं षष्टि षष्ठी विभक्तिः सत्यं गृह्णतोः गृह्णताम् गृह्णतौ गृह्णतः गृह्णतौ गृह्णतौ गृह्णतोः गृह्णताम् गृह्णतो गृह्णताम् गृह्णतो गृह्णन् इति प्रथमा विभक्ति एकवचनरूपम् अस्तु ददत्यां किं ददत्यां ददत्योः द्वितीया विभक्ति न सप्तमी सप्तमी भवति सप्तमी सप्तमी विभक्ति ददत्यां ददत्योः ददत्सु ददत्सु ददत्याम् इति अस्ति किल अतः प्रायः स्त्रीलिङ्गं वा न भवति किल ददतीषु इति भवति तर्हि ददत्यां ददत्योः ददतीषु इति भवति ददत्योः ददतीषु इति ददतीषु ददतीव प्रथम एकवचनं ददत्सु इति भवेत् आम् सत्यं ददतीषु अस्तु अनन्तरं वर्धमानाय चतुर्थी वर्धमानाभ्यां वर्धमानेभ्यः सम्यक् मानाय अत्र वर्धमानेभ्यः लज्जमानेन लज्जमानाभ्यां लज्जमानया स्त्रीलिङ्गं मानया लज्जमानया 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 रमाभ्यां रमाभिः लज्जमानया लज्जमानाभ्यां लज्जमानाभिः अस्तु अत्र एकम् अहं वदामि अत्र वयम् एकनिमिषम् अत्र मम मनसि किमपि आगतम् अतः अहं वदामि अत्र भवन्तः अस्तु अकारान्त पुल्लिङ्गशब्दस्य तृतीया विभक्तिरूपाणि कानि इति वदन्ति वा अस्तु एकनिमिषं रामेण अस्तु रामैः इदानीं हरिशब्दस्य रूपाणि वदन्तु हरिणा हरिणा हरिभ्यां हरिभिः हरिणा हरिभ्यां हरिभिः हरिभ्यां हरिभिः इदानीं लता शब्दस्य
लतया लताभ्यां लताभिः। अत्र पश्यन्तु प्रायः सर्वत्र बिः बिः इति आगच्छति परन्तु रामशब्दस्य एव रामैः इति आगच्छति वस्तुतः एकनिमिषं किञ्चित् अत्र लिखामि भवन्तः एतत् जानन्ति वा भद्रं कर्णेभिः शृणुयामदेव। अत्र पश्यन्तु एतत् वाक्यं पश्यन्तु अत्र किम् एतस्य अन्वयः कः कर्णेभिः वयं भद्रं शृणुयामः। देवाः शृणुयामः। न देवाः देवाः शृणुयामः। देवाः के देवाः सम्बोधनं देवाः वयं शृणुयाम एव न तु देवाः कर्णेभिः कर्मणिप्रयोगः। वयं शृणुयामः। स्पेशल् सत्यम् अत्र पश्यन्तु कर्णेभिः इति रूपं कर्णैः इति न वस्तुतः कर्णैः इति इदानीं तु वयं कर्णैः इति वदामः तृतीया बहुवचनरूपम् एव परन्तु प्राचीनरूपम् आसीत् कर्णेभिः तत्र रामेभिः प्रायः आसीत् प्राचीनेषु कालेषु इदानीन्तनकाले वयं रामैः इति वदामः अस्तु परन्तु लौकिकसंस्कृते कर्णैः इत्येव वदामः न तु कर्णैः अस्तु अत्र अग्रिमः प्रश्नः आवरणे लिखितस्य धातोः शत्रन्तरूपेण शाणजन्तरूपेण वा रिक्तस्थानं पूरयत भवन्तः जानन्ति अस्तु शब्दस्य लिङ्गं वचनं विभक्तिः च युक्तं स्यात् इति अस्तु एतत् कुर्मः बालकः शृण्वन् प्रयाणं करोति शृण्वन् प्रयाणं करोति अनन्तरं नृत्यन्त्यः बालकाः गौर्यः नो नृत्यत्याः नृत्यतीः द्वितीया बहुवचनं। नृत्यतीः बालकाः बालिकाः अत्र द्वितीया विभक्तिः त्वं बालिकाः पश्य द्वितीया विभक्तिः राइट नृत्यतीः बालिकाः ट्रिक क्वेश्चन नृत्यन्तीः अथवा नृत्यतीः वा सत्यं where does anti come, where does ti come? तत् We knew it but now एकवचनरूपं पश्यतु। एकवचनरूपे ति इति पूर्वम् अकारः अस्ति चेत् नकारः आगच्छति। अकारः नास्ति चेत् करोति तादृशम् अस्ति चेत् तत्र नकारः न आगच्छति। पठति तत्र पठन्ति इति भवति। अकारः नास्ति चेत् तत्र कुर्वति। सत्यम् अस्तु अत्र पठ् इति पश्यामः अत्र एकवचनरूपं पश्यन्तु
प्रथमपुरुष एकवचनरूपं तत्र पठति इति अस्ति ति इत्यनेन समाप्यते ति इत्यस्मात् पूर्वं किम् अस्ति इति द्रष्टव्यम् अकारः अकारः अस्ति अ प्लस् ति अतः पठन्ति तथा एव आगच्छति परन्तु बहुवचनरूपे यत् अस्ति तदेव स्वीकरणीयं किन्तु नकारः आगच्छति वा न वा इति निर्णयार्थमेव एकवचनं पश्यामः करोति अस्ति चेत् कुर्वति नृत्यन्ति नृत्यति नृत्यन्ति नृत्य अकारः अस्ति नृत्यन्ति नृत्यन्ति नृत्यन्त्यो नृत्यन्त्यः नृत्यन्ति नृत्यन्तौ नृत्यतीः सत्यम् अत्र करोति इति अस्ति तकारात् पूर्वम् ओकारः अकारः नास्ति अतः नकारः नकारस्य आगमः भवति अतः आगमः नास्ति अतः कुर्वति इत्येव रूपं कुर्वति यथा शैलजा महोदय उक्तवती अत्र रूपं बहुवचनरूपवत् परन्तु अत्र कुर्व इति स्वीकुर्मः तदनन्तरं ओकारः अस्ति अतः नकारः नास्ति कुर्वति इत्येव रूपं स्त्रीलिङ्गे स्त्रीलिङ्गे ददाति अत्र पश्यन्तु ददाति पुनः आकारः अस्ति अतः नकारः नास्ति ददति तत्र दद इति स्वीकुर्मः ददति इत्येव न तु ददन्ति ददति इत्येव स्त्रीलिङ्गरूपम् पुल्लिङ्गे अपि ददन् इति न भवति ददत् एव ददत् अस्ति अहं चिन्तयामि ददत् इति पुल्लिङ्गे सत्यं पुल्लिङ्गे बहुवचनं पश्यामः आम् आम् सर्वत्र इदानीं कुर्वन् कुर्वति कुर्वत् तत्र मूलरूपं कुर्व इति यत् अस्ति तद् बहुवचनरूपवत् एव तथा एव ददत् ददति ददत् महोदय तत्र किं पुनः एकवारं दर्शयतु महोदय उदाहरणं नृत्यन्त्याः एव भवति विशेषणरूपेण तत्र भवति महोदय षष्ठमपाठे उदाहरणं दत्तमस्ति तत्र सो बालिकाः विशेषणरूपं नृत्यन्त्याः प्रथमविभक्ति एव भवति तत्र न अत्र बालिकाः पश्य बालिका बालिके बालिकाः द्वितीया पश्यति अस्ति त्वं पश्य बालिकां पश्य षष्ठमपाठे उदाहरणं दत्तम् अस्ति तत्र मयूर्याः पश्य नृत्यन्त्याः मयूर्याः पश्य प्रथमविभक्ति एव न अस्तु अवगतम् चिन्ता नास्ति तत्र ईकारान्तपदं मयूरी अत्र आकारान्तपदम् कर्मपदमेव किं पश्य इति अवगतं मया महोदय क्षम्यताम् अस्तु चिन्ता नास्ति अत्र अग्रिमं बालकस्य नाम आनन्दः गायन् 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 गायन्तौ गायन्तः गायन्तौ गायन्तौ गायन्तः गायतः गायतः बालकस्य नाम आनन्दः गायतः
गायतः बालकस्य नाम। गायतः बालकस्य नाम आनन्दः। भवान् यथा भवत् शब्दः अस्ति तथा एव भवतः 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 तथा भवान् गायतः गायतः। एतदर्थं पूर्णं शब्दम् उच्चैः वक्तुं तभी then only you get it. You have to say it aloud. Start from the beginning. चिन्ता मास्तु भवत्याः गृहे एव लिखति किल अतः अन्येषां पीडना न भवति। Start the table right from the beginning. अथवा मया न शक्यं मम वयसि सर्वं शक्यमेव। अत्र मम एकः शिक्षकः अवोचत् यत् एतदर्थं वयं किं कुर्मः इत्युक्ते अभ्यासं कुर्मः, एवं कुर्मः विशेषण विशेष्य भावत्वेन अभ्यासं कुर्मः। इदानीं पठन् बालकः, पठन्तं बालक, पठन्तं बालक, पठता बालकेन, बालकः बालकस्य, तथा पुनः पुनः पठति बालके, तथा पुनः पुनः वदामः चेत् झटिति आगच्छति इति। अतः तत् कुर्वन्तु, निश्चयेन लाभाय भवति। भवतां सम्भाषणसमये अपि एवं बहु लाभाय अत्र माता कंपमानाय आत्मनेपदं शानच् प्रत्ययं कंपमानः कंपमानाय। उत्तमं। कंपमानाय बालकाय उष्णपेयं दत्तवती। अस्तु। अनन्तरं भोजनं जनैः जलं पीयते। कृतवद्भिः जनैः जलं पीयते। कृतवान् भोजनं कृतवान् अस्तु। तवतु तवदन्तं रूपमपि सम्यक् एव, परन्तु अर्थः भिन्नः भवति। अत्र तु शत्रन्त रूपमेव वदामः। भोजनं कुर्वद्भिः भवद्भिः इति वदामः किल, तथा कुर्वद्भिः जनैः जलं पीयते। वस्तुतः अत्र शत्रन्तरूपेण शानजन्तरूपेण वा इति दत्तमस्ति। अत्र शानजन्तरूपमपि उपयोक्तुं शक्यते एव। कृ धातुः उभयपदी अतः कुर्वाणैः जनैः तथापि वक्तुं शक्नुमः एव। वस्तुतः कुर्वाणः यदि वयं सम्भाषणे पश्यामः, कुर्वाणः जनः तथा कुर्वन् जनः अथवा कुर्वत् जनः ततोपि बहु उपयुक्तः भवति। आचार्याणां वा सम्भाषणे पश्यन्ति चेत् शानजन्तरूपाणि इतोपि उपयोक्तानि भविष्यन्ति। अतः कुर्वाणैः जनैः इत्येव ते वदन्ति। आवरणे दत्तानां शब्दानां सतिसप्तमी रूपं लिखत। अथवा
सत्सप्तमी रूपं लिखत चाकलेहः दत्तः शिशुः चाकलेः दत्ते चाकलेः दत्ते chocolate is it chocolate is it सत्यं सत्यं चाकलेः दत्ते लेहः कस्मात् धातोः आगच्छति संस्कृते लिह् धातु to lick लेह्यम लेह्यम also comes from that Lep. Lep is different, no? That is paint. Okay. पेंट अथवा पेस्ट तथा इदानीन्तनकाले तत्र कापी पेस्ट इति तत्र लेपयति इत्येव वदामः परन्तु लेपनम् इत्युक्ते स्मियरिंग तथा स्मियरिंग लेपनम् अस्तु चाकलेहः अस्तु अत्र अस्तु संस्कृतभाषायां लेखः इति शब्दः अस्ति अतः प्रायः चाकलेखः इति ते वदन्ति अस्तु घण्टारवः जातः छात्राः घण्टारवे जाते Bell ringing, right? Bell ringing. गते गते घण्टारवे गति Yeah, गति. So I go into Hindi. जाता है. तत्र रव घण्टा रवः रवः इत्युक्ते साउंड शब्दः इति सामान्य अर्थः शब्द परन्तु सूक्ष्म अर्थः अस्ति रव Make people scream. स्क्रीम् अथवा रोर् अथवा लेट् औट् अ टेरिबल् श्रीक् तथा अर्थः अस्ति इदानीं रावणः इति नाम अस्ति किल so he who makes this shrieking iti terrible to hear kind of sound ravah iti tasya ghantaravah asti bhavati anantaram puja samapta Pujayam samaptayam. This I have a doubt about this Ghantaravaha Jataha. How did you say it is from Gata? Jayate from that. So Jate only it should be there. Satyam. Ghantarave Jate. Jate. That only is correct. The Gate should not come because it is from Jayate. Satyam. Isn't it? Jate only it is. जाते एव सप्तमी रूपं पूजायां समाप्तायां प्रसाद वितरणं क्रियते उत्तमम् अस्तु माता अल्पाहारं दत्तवती बालकेषु उत्थितवत्सु But actually, it could be Pullinga as well as Strilinga, isn't it? Balakaha to Pullinga. Balikasu nartitavatsu janaha karatadanam kritavantaha. एवं वा नर्तितवत्सु वा नर्तितवतीषु Patishu, right? Patishu. अस्तु So balikasu nartitavatishu. उत्तमम् नकारः भवति अत्र नर्तितवन्तीषु आमां नृत्यन्ति इति अस्ति किल अतः नर्तितवन्तीषु नकारः भवति तत्र आमां
नृत्यति परन्तु इति अस्ति। नर्तितवत्यः नर्तितवत्यः नर्तितवती नर्तितवत्यः नर्तितवन्त्यः नर्तितवत्यः नर्तितवतीषु वतीषु न अत्र नर्तितवती इति किं कीदृशं रूपं? नदीवत् प्रवदन्तं शत्रन्तं नास्ति। शत्रन्तं नास्ति। नर्तितवती करेक्ट। नर्तितवती नदीवत् अस्ति। नदीवत् like that. So नर्तितवतीषु वतीषु नर्तितवती नर्तितवतीषु अस्तु। अत्र आवली नर्तितवन्त्यः इति नास्ति, नर्तितवत्यः इति अस्ति। अतः नर्तितवतीषु। सत्यं सत्यम्। एवं भवन्तः एतत् सर्वं जानन्ति एव। सुलभः अभ्यासः। We forgot everything now. चिन्ता मास्तु, पुनरवलोकनं कृत्वा सर्वं झटिति पुनः आगच्छति मनसि। अनन्तरं सन्धि कार्याणि। अस्तु, अत्र सन्धिनाम लिखत इत्यपि दत्तमस्ति। अतः सर्गसन्धि कः योगः चन अहं करोमि कः योगचन अहं करोमि महत् यशः शिष्यः ते षट्मुखः षट्सन्धि। अस्तु, सन्धि नाम अपि आवश्यकम्। अतः भवन्तः तस्य परीक्षायाः पूर्वम् एकवारं नामानि किं व्यञ्जनसन्धि स्वरसन्धि पर्याप्तम् अपि च सन्धेः नाम अपि अस्तु, व्यञ्जनसन्धिः इति पर्याप्तं नास्ति इति चिन्तयामि। तत्र ष्टुत्वं ष्टुत्वं चर्त्वं तथा लेखनीयं भवति। परन्तु विसर्गसन्धेः उपयोगे प्रायः विसर्गसन्धिः इति लिखामः। शिष्यः ते शिष्यस्ते तत् पर्याप्तम्। परसवर्णसन्धिः। अहं करोमि अनुनासिकः सन्धिः। अनुनासिकः अस्ति। अनुनासिकः। अस्तु अस्तु, तद् भवन्तः परिशीलयन्तु। वस्तुतः अस्माकं किम् अस्माकं लिङ्क् किम् आसीत्? अनुनासिक नास्ति, परसवर्णः एव। प्रथमम् अहं करोमि इति अस्ति, तत्र व्यञ्जनम् अस्ति, अतः स्वारः भवति प्रथमम्, अनन्तरं परसवर्णः एव भवति। परसवर्णः अहम् इति तत्र मकारस्थाने प्रथमम् अनुस्वारः लिखामः, अनन्तरं परसवर्णः भवति। अनुनासिकसन्धि यदा द्वितीयपदे अनुनासिकवर्णः अस्ति चेत् तत्र एव अनुनासिकसन्धि भवति।
अत्र का इति कर्कषव्यञ्जनं किल सत्यं सत्यं प्रथम अक्षरं पञ्चम अक्षरं नास्ति आम् अतः कः सन्धिः परसवर्णसन्धिः परसवर्णसन्धिः अत्र व्यञ्जनसन्धीनां निमित्तम् अहम् एकं स्प्रेड्शीट् सज्जीकृतवान् प्रायः भवन्तः जानन्ति संक्षिप्तरूपेण भवन्तः द्रष्टुम् इच्छन्ति चेत् एतद् एकवारं परसवर्णसन्धिः I think it is Anuswara Sandhi. Yeah, Anuswara Sandhi is what I'm thinking. No? It gets replaced by. And then it is इति Parasavarna. ङकारः अस्ति किल अनुस्वारः इत्युक्ते तत्र अनुस्वार अक्षरं डाट् बिन्दु भवति तदेव अनुस्वारः अनन्तरं आम् सत्यं सत्यम् अत्र मनसि एतद् स्थापयन्तु सन्धेः नाम कः आदेशः अथवा कः आगमः इति अनुसृत्य भवति अतः अनुस्वारसन्धिः इत्युक्ते अनुस्वारः तत्र आदेशः यत्र आदेशरूपेण अनुस्वारः आगच्छति तत्र अनुस्वारसन्धिः रामं प्लस् वन्दे रामं वन्दे इति भवति तत्र अनुस्वारः आदेशः अतः अनुस्वारसन्धिः इति नाम परन्तु अहं प्लस् करोमि तत्र मकारस्य स्थाने नकारः आदेशः नकारः तु अनुनासिकः अतः अत्र वाग् प्लस् मूलं वाङ् मूलं एवं स्मरन्तु अस्तु किन्तु करोति इति तत्र का अनुनासिकवर्णः नास्ति अतः नास्ति परन्तु अत्र अतः परसवर्णः परसवर्णसन्धिः इति परसवर्णसन्धिः वा पुस्तके दत्तम् अस्ति अस्ति अत्र अस्मिन् पत्रे अस्ति नन्दति अस्तु एवं वा अस्तु अस्तु तर्हि प्रायः प्रथमम् अनुस्वारसन्धिः भवति अनन्तरं परसवर्णसन्धिः भवति सन्धिद्वयं तत्र तर्हि अहं प्रथमम् अहं प्लस् करोमि अहं करोमि तत्र अनुस्वारः एवम् आगच्छति अहं करोमि तदनन्तरम् अत्र परसवर्णसन्धिः इति भवति वदति वा अहं करोमि आं महोदय मकारस्थाने अनुस्वारः प्रथमं भवति तत् अनुस्वारसन्धिः अनन्तरम् अनुस्वारस्थाने ङकारः भवति तत् परसवर्णसन्धिः अस्तु उत्तमम् एतत् किञ्चित् अस्तु एतत् सर्वं संस्कृत पठनसमये सन्धिनामानि ज्ञातव्यानि इति किमपि नास्ति परीक्षार्थमेव वयं सन्धि नामानि जानीमः अतः अस्तु तत्समये पश्यन्तु सन्धीनां नामानि कानि परन्तु वस्तुतः मुख्यः अंशः अस्ति यत् वयं सन्धिविभजनं कर्तुं शक्नुयामः वा सः एव मुख्यः अंशः अस्ति एवं संयोज्य सन्धिनामलिखत उद्डयते उड्डयते जस्तुसन्धिः तथा किमपि लिखतु तावदेव अहम् एकं प्राजेक्ट् कृतवती सुन्दरकाण्डम् एकं सर्गं स्वीकृत्य तत्र सन्धि कृतवती सन्धि प्राजेक्ट् तत्र सम्यक् स्मरामः वेरी गुड शेयर इट विथ अस वेरी गुड अस्तु आम् अभ्यासेन एव मनसि तिष्ठति सर्वम् अस्तु संयोजयत किम् अत्र अस्ति
match the following तथा किमपि वा बृहन्नगरं Oh, you have to. Oh, which sandhi it is? Anunasika sandhi. Anunasika अनुनासिक सन्धि विपद्कालः विपत्कालः चत्वसन्धि वक्रञ्चलति त्यज अनुस्वारसन्धि धनुष्टङ्कालः ष्टुत्वसन्धि अस्तु अधो निर्दिष्टान् शब्दान् उपयुज्य वाक्यरचनां कुरुत उत्तमम् अस्तु एतद् किञ्चित् कुर्मः बहु लाभाय भवति परीक्षार्थम् एव इति नास्ति अस्माकम् अवगमनार्थमपि आगत्य अस्तु एकः अथवा एका एव कृपया वदतु कः अस्तु आगत्य कः वदति अहं गृहम् आगत्य भोजनं कृतवान् उत्तमं सम्यक् अनन्तरम् अस्तु एतत् सर्वं सुलभमेव द्रष्टुम् इति सुलभं तद् इदानीं न कुर्मः पठताम् अस्तु कः वक्तुम् इच्छति पठताम् पठेत् पठतां पठन्तु आत्मनेपदी पठतां प्रथम पुरुष एकवचने पुस्तकं पठतां पाठं पठतां पठतु परस्मैपदी अस्ति परस्मैपदे पठतु it is lot द्विवचनं न द्विवचनं परस्मैपदी द्विवचनं पठतु पठतां पठन्तु right पठतां पठन्तु पुस्तकौ पठताम् अस्तु तद् सम्यक् एव किं मध्यमपुरुष न पठताम् इति मध्यपुरुष तत्र पठताम् इति बालकौ पाठं पठताम् बालकौ पाठं पठतां तत् सम्यक् परन्तु वस्तुतः पठताम् इति षष्ठी अपि भवितुं शक्नोति पठतः शत्रन्त षष्ठी बहुवचनं पठतः पठतोः पठताम् पठताम् पठतां तत्र पठतां बालके एकं वाक्यं पठतां बालके मनसि शान्तिः अस्ति पठतां बालकानाम् एकवचनमेव न बहुवचनं वा पठतां बालकानां भोजनं ददातु पठतां बालकानां வேண்டாமா படியில நிக்காது மாமா ப்ளீஸ் மா பின்னாடி தேன் இருக்காயோ வேண்டாம் पठतां बालकानां कृते भोजनं ददातु तथा किमपि अस्तु पठतां षष्ठी अस्ति महोदय षष्ठी बहुवचनं बालकानां राइट किं पठतां बालकानां किं पठतां बालकानां अत्र अस्ति पठतां बालकानां कृते पठतां बालकानां विद्यालयम् अत्र अस्ति पठतां बालकानां भयं नास्ति पठतां बालकानां भयं नास्ति भीतिः ते अस्ति चेत् पञ्चमी भवति परन्तु किमर्थं भीतिः अस्तु What is the form for napumsakalingam? That is also patatam, no? तदपि पठतामेव सत्यं प्रायः पठतां मित्राणां पुस्तकम् अत्र अस्ति किमपि
गच्छन्तीषु तत्तु गच्छन्तीषु सप्तमी बहुवचनं बालिकासु सप्तमी बहुवचनमस्ति सति सप्तमी उपयुज्य वाक्यं वक्तुं शक्नुमः अस्तु भवती सति सप्तमी उपयुज्य वाक्यम् एकं वदतु बालिकासु गच्छन्तीषु something happened. अस्तु गच्छन्तीषु बालिकासु निशब्दः अभवत् गच्छन्तीषु बालिकासु शीला उन्नता something like that. Okay. सम्यक् सम्यक् सः सप्तमी प्रयोगः नास्ति परन्तु आं सम्यक् एव रूपं वाक्यं सम्यक् अस्तु ददतः ददतः ददतौ ददतः षष्ठी अपि अस्ति द्वितीय बहुवचनं प्रथमा द्वितीय बहुवचनं द्वितीय ददतः कवचकुण्डलं ददतः कर्णस्य पुण्यं परन्तु ददतः बहुवचनम् अपि अस्ति एकवचनमपि अस्ति एकवचनं षष्ठी अथवा पञ्चमी four options एकवचनं four options are thing त्रीणि ऑप्शन्स् द्वितीय बहुवचनं पंचमी एकवचनं षष्ठी एकवचनं प्रथम बहुवचनं न प्रथम किं भवति ददतौ ददतः न बहुवचनं पुल्लिङ्गे four options are there अस्तु अस्मिन् सन्दर्भे ददतः सत्यं तत्र प्रथमा बहुवचनरूपमपि ददतः एव उत्तमम् अस्तु लज्जमाना एतत् सुलभं प्रथमा एकवचनं स्मरन्ति इति अस्तु तदपि प्रथमा एकवचनरूपं स्मरन्ति अस्तु अनन्तरं गणे अनर्हं पदं पृथक् कुरुत अहल्या सीता रुक्मिणी मन्दोदरी एतत् किम् मन्दोदरी रुक्मिणी पञ्चकन्या रुक्मिणी अन्तर्भूता नास्ति पञ्चकन्यासु रुक्मिणी अन्तर्भूता नास्ति अहल्या सीता द्रौपदी मन्दोदरी तेषां रुक्मिणी अन्तर्भूता नास्ति विषयः अस्ति तत्र सङ्ग्राह्यविषयः अस्ति कृष्णः स्कन्दः तर्हि एतदपि कृष्णः तत्र रामं स्कन्दं हनुमन्तं वैनदेयं दुःस्वप्नं रात्रि शयनात् पूर्वं वक्तव्यश्लोके अस्ति कृष्णः अनर्गः नास्ति तत्र रामं स्कन्दं हनुमन्तं वैनतेयं नित्यं दुःस्वप्नं तस्मिन् एवम् अस्तु अस्तु उत्तमं सङ्ग्राह्यविषयः अस्ति वा सङ्ग्राह्यविषयेषु भवति अस्तु कन्नडभाषया आङ्ग्लभाषया वा अनुवदत अस्तु माता गीतं शृण्वती पाकं कृतवती अस्तु एतत् सर्वं प्रायः वयं कर्तुं शक्नुमः आङ्ग्लभाषया वदन्तु मदर् कुक्स् mother cooks listening to music अस्तु while
listening. Who will Who will listening to not music, take the mother who cook. will Mother not cook. take care of the guest coming to the house? सत्यं अस्तु एतत् सर्वमपि पाठेषु भवति पाठेषु तत्र वाक्यानि उदाहृतानि सन्ति किल तेषु एतानि वाक्यानि भवन्ति एव तदपि न जानीमः चेदपि अस्मिन् सन्दर्भे अनुवादः क्रियते एव सुलभतया क्रियते अस्तु अनन्तरं संस्कृतभाषया अनुवादः गिव् द पेन् टु रन्निङ्ग् बाय् धावते न बालक धावते बालकाय लेखनीं ददातु धावते बालकाय. The culprit shivers while speaking. Culprit. सम्भाषणं कुर्वन् कम्पते कल्प्रेट् किमस्ति अस्तु भाषमाण इत्युक्ते दोषी. while speaking how do you सम्भाषणं कुर्वन् सम्भाषणं कुर्वन् भाषमाण अस्तु कल्प्रिट् निमित्तं कः शब्दः अस्ति दोषी इति अहम् उक्तवती. दोषी वा अस्तु अस्तु स्त्रीलिङ्गपदं वा दोषी न न न अहं पुल्लिङ्गे एव वदामि. भाषमाणे दोषी दोषिन् दोषी अपराधी पापी दोषिणौ दोषिणः अथवा अपराधी पापी भाषमाण अपराधी सम्पत्ति अपराधी अस्तु अस्तु भाषमाणः अपराधी कम्पते तथा वा अथवा कम्पमानः अपराधी भाषते not while shivering right while speaking अस्तु भाषमाणः अपराधी कम्पते उत्तमम् अस्तु cows come when Krishna plays the flute. You can use Sati Saptami there. Sati Saptami अस्ति. किमर्थम् अत्र सति सप्तमी इति एकनिमिषं पश्यन्तु अत्र कर्ताद्वयं कृष्णः धेनवः आगच्छन्ति कृष्णे मुरलीं वादयते कृष्णे वादयते धेनवः आगच्छन्ति तत्र वादयति आगच्छति वा वादयते वादयति वादयन् so vadayati will be the saptami vadayati krishne vadayati murali is अथवा वेणुं किमपि वेणुं कृष्णे वादयति अथवा कृष्णे अथवा निश्चिति अथवा उभयपदी इत्यपि वक्तुं शक्नुमः उभयपदी निजन्तप्रयोगे उभयपदी भवति परस्मैपदी धातुः अपि निच् कारणेन आत्मनेपदी रूपमपि भवति अस्तु तर्हि
वादयते अपि भवति वादयति अपि भवति वादयति वादयमाने इति भवती वदति वा? आम् आम् अस्तु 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 वेणुं वादयति किमपि गावः आगच्छन्ति तथा उत्तमम् उत्तमम् ओ एवम् अहं न ज्ञातवान् निजन्त 99% उभयपति भवति एवम् अस्तु सम्यक् when threatened by mother son studies astu when threatened by ka kriya threatened mata tadayat Tada is beating. Tadaya ityukte beating beating tarjayati. That is what is called tarjani, no? This finger is called tarjani because it tarjayate, then it becomes passive. Tarjyamana भीषयति भत्सयति भत्सयति condemns censures तथा अस्तु threaten अस्तु सम्यक् मात्रात् तर्ज्यमाने बालकः पठति No, matra. When threatened by mother. But tarjyamane. tarjamane matari but somehow that matra tarjamane sounds better. I don't know why. सप्तमी तु मातरि अस्ति यदा तदा तर्जयति इति परस्मैपदी अतः शत्रन्तम् एव भवति शानज् तर्जयति परस्मैपदी तर्जति threatened by then it becomes मात्रा तर्ज्यमानः बालकः पठति तत् सम्यक् मात्रा तर्ज्यमानः बालकः पठति the son who is threatened by the mother studies तत् सम्यक् सति सप्तमी नास्ति इति दत्तमस्ति अतः काल सम्बद्धः कोऽपि शब्दः अत्र अपेक्षितः मातरि तर्जयति अत्र सति सप्तमी नास्ति तृतीय मात्रा तर्जयन् मात्रा तर्जयन् पुत्रः I think you can use मात्रा तर्ज्यमाने you can still use that मात्रा तर्ज्यमाने बालकः पठति तत् सम्यक् तर्ज्यमाने that you can use you don't have to have that matra need not be in saptami matra tarjamane patati matra tarjamane patati on being threatened there are so that people who do words no in that case because it is a passive voice this is Anuradha Mahadev kim exactly translation. Why is it tarjamane? What is it, Mahoday? I can't understand. No, bhavati kim prishhtavati? No, you said cows come when Krishna plays the flute. So two doers are there. Similarly, here also two doers are there. So it should be Sati Saptami. No, tatha nasti. Astu. Yat bhavati vadati tat samyak. Atra ekanimsham. Aham vadami. Yadi. Atra
एकनिमिषम् इदानीं See, like किं रामः पतति रामः கொஞ்சம் வெயிட் பண்ணுங்க ஒரு 5 நிமிஷம். एवं रामः पतित्वा रामः उत्तिष्ठति तथा वयं लेखितुं शक्नुमः परन्तु अत्र माता तर्जयति बालकः पठति अत्र माता तर्जयित्वा बालकः पठति इति एवं मास्तु एवं लेखितुं न शक्नुमः एवं मातरि तर्जयति मातरि तर्जयन् इति भवति अतः तर्जयन् अत्र बालकस्य विशेषणम् अस्ति तर्जयन् एकनिमिषं मातरि तर्जयत्यां बालकः पठति एवं सति सप्तमी इति उपयुज्य लेखितुं शक्नुमः अत्र न परन्तु अत्र बालकस्य विशेषणं तर्जनं तदपि भवितुम् अर्हति एकनिमिषं तदपि भवितुम् अर्हति एकनिमिषम् अत्र when the mother scolds the boy studies when the mother scolds the boy studies अत्र कालसम्बन्धः अस्ति क्रिया द्वयो अस्ति क्रियाद्वयं कालसम्बन्धः अस्ति कालेन क्रियाद्वयं सम्बन्धितम् अस्ति अतः when the mother scolds the boy studies इदानीम् एवमपि लेखितुं शक्नुमः यथा नरेश महोदयः वदति हेमा महोदया वदति मात्रा तर्ज्यमानः बालकः पठति अत्र तु कालसम्बन्धः इति किमपि नास्ति इत्युक्ते boy who scolded by the mother study boy who is scolded by the mother studies एवं no but matra tarjamane balakah patati why that cannot be tarjamane being scolded that alone can come in saptami no that matari need not come because that matra has to by the mother because that has to be in but then tritiya vibhakti only tarjamane alone can be in saptami we cannot but who is it describing the tarjamane is it tarjamane balakah right who is it describing who is it describing see being scolded by the mother there also that being scolded is it refers only to the boy so if it so matra they have to be in the same आवश्यकं तत्र it should become saptami right how do you emphasize at the time he scolded the mother mother scolded how do you emphasize that saptami only that tarjamane is in saptami tarjamane being on प्रायः तर्जयन्त्याम् चिन्तयामि अस्तु अत्र मात्रा तर्ज्यमाने इति सम्यक् न श्रूयते on being scolded तर्ज्यमाने तथा एवं
तर्ज्यमानः तत्तु बालकस्य विशेषणम् अस्ति तत् मातर विषय न गच्छति तर्ज्यमानः बालकस्य विशेषणम् अस्ति न तु किमपि मातरः Then Ujanta for Tarjama. Was boy didn't scold. Atra prayah boy was scolded. But if we use Saptami, who scolds also takes the seventh case. Yeah, seventh case, exactly. Yeah. Sati Saptami chet tata bhavati. Astu. So here it is not Sati Saptami, but the Tarjamana will take the Saptami Vibhakti on being Saptami Vibhakti. But the It is not sentence Sati they have given is not matching, right? So it will not be given. Mark will not be given for that kind of a you won't. Yeah, it says when the mother scolds, the boy studies, not. It's an alternate way of saying it. So let's make it simple. Yada tarjayati. Yada mata tarjayati tada balakah padhati. Yeah, that's probably okay. It's not like upon the mother scolding, right? So maybe when we can use yada tada, right? Astu am. किन्तु प्रायः शिक्षास्तरे सति सप्तम्याः अपेक्षा अस्ति आम् यदा कदापि उपयोक्तुं शक्यते एव तदर्थमपि अङ्काः दीयन्ते एव तत्र कोऽपि संशयः नास्ति अस्तु अन्तिमं वाक्यमस्ति द गर्ल् हू इस् रैटिङ्ग् थिङ्ग्स् लिखन्ति बालिका चिन्तयति लिखन्ति बालिका चिन्तयति उत्तमम् अस्तु एवम् अतः भवन्तः एतस्मात् एव जानन्ति बहूनां प्रश्नानाम् उत्तराणि इदानीमेव भवन्तः जानन्ति इति प्रायः अत्र अर्ध पत्रेण अधिकं भवन्तः जानन्ति इदानीमेव जानन्ति अवशिष्टाः अंशाः तु प्रायः सुभाषितानि सूक्तयः प्रहेलिकाः इत्यादयः सन्ति अतः वयं प्रायः किं कुर्मः अहं वक्ष्यामि अहं तु न भविष्यामि अतः भवन्तः मिलित्वा तत्र पुनः परिशीलनं कुर्वन्तु इदानीम् एकनिमिषम् अहं किं करोमि इदानीं समयः जातः अतः अहं मङ्गलं कृत्वा कक्षां समापयामि परन्तु कृपया अत्र भवन्तु तदनन्तरं सूचना अस्ति अस्तु अहं मङ्गलं वदामि ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् अस्तु